इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः अयम् संजय दत्त सती आदौ मुख्याः वार्ताः भारतेन स्पष्टीकृतं यत् कोविड 19 इति वैश्विक कारणेन ऐषमो भारत रूस वार्षिक शिखरोपवेशनस्य स्थगनम् उभाभ्यामपि राष्ट्राभ्यां परस्पर विचारपरो निर्णयो वर्तते। रूसदेशीयेन राजदूतेन स्पष्टीकृतं यत् संक्रमणकालेऽपि उभयोः देशयोः सम्बन्धाः यथावस्थमेव प्रवर्तन्ते इति। प्रधानमन्त्री नरेन्द्रमोदी शुक्रवासरे प्रधानमन्त्री किसान सम्मान निध्यन्तर्गतं वित्तीय साहाय्य लाभं प्रवर्तयिष्यते। नवकोटि कृषक लाभार्थिभ्यो 18,000 कोटि रूप्यकाणां साक्षात् लाभः। कृषकै साकं विचार विनिमयम् अपि करिष्यति असौ। प्रधानमन्त्री नरेन्द्रमोदी अद्य प्रातः 11 वादने विश्वभारती विश्वविद्यालयस्य शताब्दि समारोहं सम्बोधयिष्यते। अवधेयं यत् गतशताब्दस्य 21वें वर्षे गुरुणा रवीन्द्रनाथ ठाकुरेण अयं विश्वविद्यालयः संस्थापितः आसीत्। अपि च कोविड 19 इति वैश्विक संक्रमणं धूलिसात्कर्त् कोरोना प्रतिरोधि वीराणां प्रयासाः साफल्यं यान्ति। साम्प्रतं कोरोना प्रत्यवाप्तमितौ परिष्कारः विवर्ध्य प्रतिशतं 69.96% समजायत। प्रिय श्रोतारः, कोरोना इति वैश्विक संक्रमणं विरुध्य राष्ट्रं ऐक्य भावनया युध्यते। भवन्तोऽपि अस्माभिस्साकं संकल्पत्रयं स्वीकुर्वन्तु। मुखनासिकाच्छादकं सन्धारयन्तु। सामाजिकदौर्यं परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। इति अधुना वार्ताः विस्तरेण। भारतेन स्पष्टीकृतं यत् ऐषमो भारत रूस वार्षिक शिखरोपवेशनं कोविड 19 इति वैश्विक संक्रमण कारणात् नैव जातम् इति। उभाभ्यामपि राष्ट्राभ्यां परस्पर सहमति परो निर्णयो अवर्तत। भारत रूस वार्षिक शिखरोपवेशने अवोचन् विदेशमन्त्रालयस्य प्रवक्ता अनुराग श्रीवास्तव अचकथत् यत् असत्यपरं भ्रामकं च वृत्तप्रसारणं नैवास्ति उचितम्। रूसदेशीयेन राजदूतेनापि भारत रूस शिखरोपवेशनं समाश्रित्य प्रकाशितः लेखः वास्तविक तथ्यरहितः प्रतिपादितः। तेन प्रोक्तं कोविड 19 इति वैश्विक संक्रमण अवधौ अपि उभयोर्देशयोः सम्बन्धाः प्रगतिपथि यथावस्थमेव प्रवर्तन्ते इति। प्रधानमन्त्री नरेन्द्रमोदी श्वः शुक्रवासरे दृश्यश्रव्यपरान्तर्जालीय माध्यमेन प्रधानमन्त्री किसान सम्मान निधि इति योजनान्तर्गतं वित्तीय लाभपरं मासदेयं प्रवर्तयिष्यते। प्रधानमन्त्रिणः मोदिनो अनेन पदक्षेपेण एकस्मिन्नेव क्षणे 9 कोट्यधिक लाभार्थि कृषकेभ्यः 18,000 कोटि रूप्यकाणां हस्तान्तरणं भविता। आयोजनावधौ कृषकै साकं प्रधानमन्त्रिणः संवादोऽपि अनुष्ठास्यते इति। कृषकाः योजनायै अस्यै स्वीय विचारान् प्रकटयिष्यति। अपि च कृषकेभ्यः प्रारब्ध योजनानां विषये अपि स्वीय मतम् उपस्थास्यन्ते इति। अवसरेऽस्मिन् केन्द्रीय कृषि कृषक कल्याण मन्त्री नरेन्द्र सिंह तोमरोऽपि उपस्थितो भविता। अवधेयमस्ति यत् एतद् योजनान्तर्गतं 6,000 रूप्यकाणां वित्तीय लाभः प्रदीयते। प्रधानमन्त्री नरेन्द्रमोदी अद्य प्रातः 11 वादने शान्तिनिकेतनस्थ विश्वभारती विश्वविद्यालयस्य शताब्दि समारोहं सम्बोधयिष्यति। अवसरेऽस्मिन् पश्चिमबंगाल राज्यीयो राज्यपालः केन्द्रीय शिक्षा मन्त्री च उपस्थितः भविष्यतः। अवधेयं तथ्यमिदं यद् विश्वभारती विश्वविद्यालयः केन्द्रीय विश्वविद्यालयः राष्ट्रिय आवश्यकतानुगुणपरः विश्वविद्यालयो वर्तते। यद्धि गतशताब्दस्य 21वें वर्षे गुरुणा रवीन्द्रनाथ टैगोरेण संस्थापितम् आसीत् इति। वार्ताः